या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। शरणमयी चंडिका सनातनी जागो। अति स्वैम्यातिरुद्भावै नतास्तस्यै नमो नमः। नमो जगत प्रतिष्ठावै दिव्यकृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु चित्तनित्या विधीयते नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु शिखान्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्त्यस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतांशखिलेषु या भूतेषु सततं तस्यै वाप्तिदिव्यै नमो नमः। चितेरूपेण या कृष्ण मे तद्वैप्यस्थिता जगत् नमस्त्यस्यै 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 नमो नमः।